हरि बोलो, हरि हरि बोलो, हरि हरि बोलो। हरि बोलो, हरि हरि बोलो, हरि हरि बोलो। नमः हरे ओम। ओम श्री परमात्मने नमः। अतो पंचदशोऽध्यायः। श्री पुरुषोत्तम योगास्त्रे भगवानुवाच अर्धमूलमधस्ताखमस्मथन्त्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत् अधश्चौरधं प्रसुता तस्य शाखा गुणप्रवरदा विषयप्रवालः तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवर्ते प्रसुता पुराणे निर्माणमोहाजितसङ्गदोषाध्यात्मनित्या विनिवृतकामाः द्वन्द्वे विमुक्तोद्भासयते सूर्यो न सङ्गोणपावकः तदङ्ग्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते उत्क्रामन्तस्थिपार्थात्मकः हरि बोलो, हरि हरि बोलो, हरि हरि बोलो। प्राणपानसमायुक्तपदवन्यं चतुर्विधम् सर्वाश्च चाहं हृदि सन्निविष्ट मतः स्मृते ज्ञानपपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहम् बालैव पुरुषो लोके क्षरश्चाक्षर एव च क्षरवः पुरुषस्तन्या परमात्मेतुर्धावतः तस्मात् कर्मकेतोः भटो सुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णाय गोविन्दाय नमो नमः। श्रीकृष्णार्पणमस्तु।